इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको युवराज भट्टराई। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी ब्रूते यत् भारतं शासने पारदर्शितायां नवाचारेषु च नवीनं मानदण्डं स्थापयति। असौ युवकानां, कृषकाणां, महिलानां च आकांक्षाः पूरयितुम् असाधारणगत्या कार्यं कर्तुं लोकसेवकान् अध्यर्थयत्। अमेरिकीय उपराष्ट्रपतिः JD वेन्सः 4 दिवसीय यात्रायां भारतं सम्प्राप्तः। अद्य सायं प्रधानमन्त्रिणा मोदिना साकं तस्य मेलनं निर्धारितमस्ति। झारखण्डस्य बोकारो जनपदे सुरक्षाबलैः साकं सञ्जाते संघर्षे 8 नक्सलवादिनोः पञ्चतां प्रापिताः। पोप फ्रांसिस सुदीर्घ रोगस्य अनन्तरं निधनम् उपगतः। प्रधानमन्त्रिणा मोदिना प्रकटिताः शोकसंवेदनाः। अपि च क्रीडायाम् IPL क्रिकेट क्रीडा स्पर्धा मालिकायां कोलकाता नाइट राइडर्स दलम् अद्य सायं ईडन गार्डन्स प्राङ्गणे गुजरात टाइटन्स दलेन साकं स्पर्धितुं समुद्यतम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी प्रोदयत् यत् भारतं शासन पारदर्शिता नवाचारादि क्षेत्रेषु नूतनं मानकं स्थापयति। अमुना प्रोक्तं यत् देशे विगते दशके क्रान्तिकराणि परिवर्तनानि जातानि सन्ति। अथ च सम्प्रति एतत् परिवर्तनं केवलं विकासे एव केन्द्रितं नास्ति, प्रत्युत एतेषु क्षेत्रेषु नूतनं मानकमपि स्थापयति। श्री मोदी अद्य नवदिल्ल्यां 17 लोकसेवा दिवसावसरे लोकसेवकान् सम्बोधयन् एतत् टिप्पणीं कृतवान्। प्रधानमन्त्रिणा देशस्य युवकानां, कृषकाणां, महिलानां च अभिलाषाणां पूरणार्थम् असाधारण गतेः आवश्यकतां रेखाङ्कयता प्रोदितं यत् तेषां स्वप्नाः अभूतपूर्वं शिखरं स्पृशन्ति। 2014 के बाद से देश में व्यवस्था परिवर्तन का एक बहुत बड़ा महायज्ञ शुरू हुआ है। हम इस तेज स्पीड के साथ खुद को तेजी से ढाल रहे हैं। आज भारत की एस्पिरेशनल सोसाइटी, भारत के युवा, भारत के किसान, भारत की महिलाएं, उनके सपनों की उड़ान आज जिस ऊंचाई पर है वो वाकई अभूतपूर्व है। आकांक्षी जनपद कार्यक्रमाणां विषये सम्भाषमाणः प्रधानमन्त्री प्रोक्तवान् यत् अस्य उपक्रमस्य माध्यमेन देशस्य विभिन्न भागेषु स्वास्थ्य, सामाजिक विकासानाम्, आधारिक संरचनानां च प्रमुख संकेतकेषु अभूतपूर्व परिवर्तनानि दरीदृश्यन्ते। अनेन भणितं यत् शासनस्य गुणवत्ता अनेन निर्धार्यते यत् शासनस्य लाभयोजनाः लोकं यावत् कियत्या तीव्रगत्या प्राप्नुवन्ति। तासां योजनानां धरातलीयस्तरे कियान् वास्तविकः प्रभावः जाजायते। अनेन अस्मिन् विषयेऽपि प्रकाशः क्षिप्तः यत् प्रौद्योगिक्याः अस्मिन् युगे शासनस्य अभिप्रायः व्यवस्थानां प्रबन्धनमेव नास्ति, प्रत्युत सम्भावनानां वर्धनम् अस्ति। निजे भाषणे श्रीमोदी जवीयस्या गत्या परिवर्तमाने अस्मिन् समये वैश्विक समाह्वानानामुपरि निश्चितदृष्टिनिक्षेपस्य आवश्यकतायामपि विशेषं बलं प्रदत्तवान्। असौ उक्तवान् यत् खाद्य, जल, ऊर्जा सुरक्षादि विषयाः साम्प्रतमपि बृहत् समाह्वानत्वेन स्थिताः सन्ति। तदपि सविशेषं दक्षिण विश्वे एतत् समाह्वानम् अधिकं वर्तते। तेजी से बदलते समय में हमें ग्लोबल चैलेंजेस पर भी गहरी नजर रखनी है। फूड, वाटर और एनर्जी सिक्योरिटी, विशेष रूप से ग्लोबल साउथ के लिए ये बहुत बड़ा संकट है। लंबे समय से चल रहे संघर्षों के कारण कई देशों में हालात और मुश्किल होते जा रहे हैं। इसका असर लोगों पर पड़ता है, रोजमर्रा के जीवन पर पड़ता है। हमें आगे बढ़ना होगा। अस्मिन् अवसरे श्रीमोदी जनपदानां समग्र विकासस्य, आकांक्षी उपखण्ड कार्यक्रमाणां, नवाचाराणां च श्रेणीषु लोकप्रशासने उत्कृष्टतायै लोकसेवकेभ्यः प्रधानमन्त्री पुरस्कारान् प्रदत्तवान्। अमुना कार्यक्रमस्य अवसरे ई-बुक इति पुस्तकद्वयम् अपि प्रख्यापितम्। अमेरिकीय उपराष्ट्रपतिः JD वेन्सः अद्य नवदिल्लीं प्राप्तः। 4 दिवसीय भारत यात्रायाम् आगतस्य अमेरिकीय उपराष्ट्रपतिः JD वेन्स इत्यस्य स्वागत सत्कारं सूचना प्रसारण मन्त्री अश्विनी वैष्णवः कृतवान्। ध्येयमस्ति यत् उपराष्ट्रपतिः वेन्सस्य एषा प्रथमा भारत यात्रा वर्तते। दिल्लीम् आगत्य अमेरिकायाः उपराष्ट्रपति JD वेन्सः तत्रत्या द्वितीया महिला च उषा वेन्सः सपरिवारम् अक्षरधाम मन्दिरं गत्वा अक्षर पुरुषोत्तम
भगवतः पुण्यदर्शनं कृतवन्तः। अथ च अद्य सायम् असौ प्रधानमन्त्रिणा श्रीनरेन्द्र मोदिना साकं सम्भाषणम् आचरिष्यति। अमेरिकीय उपराष्ट्रपतिः जेडी वेन्सस्य भारत यात्रा देशद्वयस्य द्वैपाक्षिक सम्बन्धानां प्रगतेः समीक्षायाः किञ्च अस्मिन् वर्षे फरवरी त्रयोदश्यां प्रधानमन्त्रिणः नरेन्द्र मोदिनः अमेरिका यात्रायाः अवसरे प्रख्यापितस्य भारत अमेरिका संयुक्त वक्तव्यस्य परिणामानां कार्यान्वयनस्य च कृते अवसरं प्रदास्यति। उभौ अपि पक्षौ परस्परं हितानां क्षेत्रीय विकासेषु वैश्विक विकासेषु च विचार विनिमयम् अपि करिष्यतः। झारखण्डे अद्य प्रातः कालादेव बोकारो जनपदस्य लुगु पहाड़ीति पर्वतक्षेत्रे नक्सलवादिनाम् आरक्षिबलानाम् अर्धसैनिकबलानां च संयुक्त दलस्य मध्ये संजाते संघर्षे 8 नक्सलवादिनः पञ्चतां प्रापिताः सन्ति। झारखण्डस्य डीजीपी आरक्षि महानिदेशकेन अनुराग गुप्तवर्येण आकाशवाण्या साकं सम्भाषणे प्रतिपादितं यत् अस्माकं सुरक्षाबलेन एते माओवादिनो मारिताः। श्रीगुप्तवर्यः प्रत्यपादयत् यत् प्रायः होराद्वयं यावत् प्रचलितम् इदम् अभियानं झारखण्ड जगुआर इत्यनेन बलेन तत्रत्य आरक्षि बलेन सीआरपीएफ बलेन च सम्भूय सम्पूरितम्। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि श्रुतिगम्यो भविष्यति। पोप फ्रांसिस इत्यस्य 88 वर्षवयोमिते आयौ सुदीर्घ रोगस्य कारणेन निधनं जातम्। असौ विभिन्न रोगैः पीडितः आसीत्। अथ च साम्प्रतिकेषु सप्ताहेषु तस्य स्थितिः अतोऽपि गम्भीरा जाता आसीत्। पोप फ्रांसिसः निर्धनानां कृते सहयोगाचरणस्य कैथोलिक चर्च गृहस्य नूतनाकार प्रवर्तकत्वेन अभिज्ञायते। पोप फ्रांसिसः 13 वर्षात् पूर्वं लैटिन अमेरिकीय पोप पदत्वेन प्रचितः आसीत्। असौ चर्चस्य इतिहासे सर्वाधिक वृद्ध पोपेषु एकतमः मन्यते। तस्य निधनं वेटिकन नगरस्य कासा सांटा मार्टा स्थिते तदीये एव निवासे जातम्। असौ सुदीर्घ समयात् रुग्णः चलति स्म। अथ च असौ एकमासपर्यन्तम् उपचारानन्तरं मार्च 24 निजे आवासे प्रत्यावर्तितः आसीत्। अत्रावसरे प्रधानमन्त्री श्री नरेन्द्र मोदी पोप फ्रांसिसस्य निधने गहनं दुःखं प्रकाशितवान्। सममेव वैश्विक कैथोलिक समुदायं प्रति संवेदनाश्चापि व्यक्तीकृताः सन्ति श्री मोदिना। सामाजिक सञ्जालीय सन्देशे श्री मोदी उदैरयत् यत् पोप फ्रांसिसः सर्वदा करुणा विनम्रता आध्यात्मिक साहसादीनां प्रतीकत्वेन स्मरिष्यते। श्रीमोदिना पोपेन साकं विहितानि नैजानि उपवेशनानि अपि स्मृतानि। प्रोक्तं च यत् पोपस्य समावेशितापूर्णं सर्वाङ्गीण विकासं प्रति प्रतिबद्धतया असौ प्रेरितः अस्ति। अत्रावसरे जर्मन देशस्य चांसलर इति राष्ट्राध्यक्षेण ओलाफ स्कोल्ज इत्यमुना ब्रिटिश प्रधानमन्त्रिणा कीर स्टामर वर्येण इटली देशस्य प्रधानमन्त्रिणा मेलोनी वर्यया फ्रांस राष्ट्रपतिना इमैनुअल मैक्रों इत्यमुना चापि गम्भीरः शोकः प्रकटितः अस्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी सऊदी अरब देशस्य 2 दिवसीय यात्रायां श्वः जेद्दाह नगरं सम्प्राप्स्यति। एषा यात्रा 4 दशकेषु भारतीय नेतॄणां सऊदी अरबस्य वाणिज्यिक केन्द्रस्य प्रथमा यात्रा अस्ति। प्रधानमन्त्री स्वीय यात्रावधौ एकस्मिन् समवाये कार्यरतैः भारतीय कार्मिकैः सह संवादं विधास्यति। एषा उच्चस्तरीया यात्रा भारत सऊदी अरब देशयोः सम्बन्धानां साधारण स्थितितः आर्थिक रक्षा सांस्कृतिक आयामेषु विस्तृत रणनीतिक सहभागित्वं यावत् उल्लेखनीयं परिवर्तनं प्रकाशयति। प्रधानमन्त्रिणः एषा महत्वपूर्णा यात्रा अस्ति यस्य उद्देश्यः द्वयोः देशयोः सामरिक सहभागितायाः संवर्धनं वर्तते। अपि च आईपीएल क्रिकेट स्पर्धा मालिकायाम् अद्य सायं कोलकातायाः ईडन गार्डन्स क्रिकेट क्रीडाङ्गणे कोलकाता नाइट राइडर्स इति दलस्य गुजरात टाइटन्स इति दलस्य च मुखामुखी भविष्यति। क्रीडायाः आरम्भः सायं 7:30 भविष्यति। ध्येयमस्ति यत् 7 क्रीडासु 5 स्पर्धा विजित्य गुजरात टाइटन्स दलं शीर्षस्थाने वर्तते। इति वार्ताः।